सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। चिरञ्जीविनः अरण्यवासं कुर्वन्तं धर्मराजं चिरञ्जीवी इति विश्रुतः मार्कण्डेयमहर्षिः धर्मबोधयन् आसीत्। धर्मराजः महर्षिम् अपृच्छत्, स्वामिन्, भवादृशः अन्यः कोऽपि चिरञ्जीवी अस्ति किम् इति। तदा महर्षिणा कथा आरब्धा। प्राचीने काले इन्द्रद्युम्नः नाम राजा भूलोकं पालयति स्म। सः दानशीलः, धर्मपुरुषः, राजऋषिः च। मरणानन्तरम् इन्द्रद्युम्नः स्वर्गं गतः। संवत्सराः अतीताः। महाराजेन अर्जितं पुण्यकर्मफलं क्षयं गतम् इति कारणेन सः पुनः भूलोकं प्रति प्रेषितः। मध्ये मार्गम् इन्द्रद्युम्नमहाराजेन मार्कण्डेयमहर्षिः दृष्टः। महाराजः चिरञ्जीविनं तम् अपृच्छत्, स्वामिन्, भवान् माम् अभिजानाति किम्? मार्कण्डेयमहर्षिणा प्रोक्तं न इति। इन्द्रद्युम्नः पुनः अपृच्छत्, स्वामिन्, भवतः पूर्वं जातः कोऽपि प्राणी इतोपि जीवति किम्? महर्षिः अवदत्, हिमालयपर्वतप्रान्ते प्रवारकर्णः नाम उलूकः अस्ति। सः मत्तः पूर्वमेव जातः। इन्द्रद्युम्नः महर्षिणा सह हिमालयं गतः। सः उल्लूकम् उपगम्य अपृच्छत्, भवान् माम् अभिजानाति किम्? उलूकः अवदत्, न इति। भवतः पूर्वं जातः कोऽपि प्राणी जीवति किम्? इति राज्ञा पक्षी पृष्टः। पक्षिणा उक्तम्, अनतिदूरे कश्चन सरोवरः अस्ति। सः सरोवरः इन्द्रद्युम्नसरोवरः इति निदिर्श्यते। तस्मिन् सरोवरे नाडीजङ्गः नाम कूर्मः वर्तते। सः मत्तः पूर्वमेव जातः। महाराजेन कूर्मः पृष्टः। महाराजम् इन्द्रद्युम्नं भवान् जानाति किम्? बकः तत् श्रुत्वा अश्रूणि मुञ्चन् अवदत्, आर्य, इन्द्रद्युम्नमहाराजः सहस्रं यज्ञान् कृत्वा सहस्रं यूपस्तम्भान् आरोपितवान्। तेन महाराजेन असख्याः गावः दानरूपेव प्रदत्ताः। तासां गावां कुरन्यासैः अत्रत्या भूमिः अवनता सरोवररूपेण परिणता च जाता। अयं सरोवरः एव मादर्शानां प्राणिनाम् आश्रयदाता अभूत्। एतत् सर्वम् इन्द्रद्युम्नमहाराजस्य पुण्यकर्मफलम् इति। इन्द्रद्युम्नमहाराजः इतोपि कीर्त्यते इति कारणतः देवाः भुवम् अवतीर्य इन्द्रद्युम्नमहाराजं स्वर्गं प्रति नीतवन्तः। राजा इन्द्रद्युम्नः मत्तः अपि श्रेष्ठः चिरञ्जीवी। अस्माकं कीर्तिः भूलोके यावत् स्मर्यते तावत् वयं स्वर्गवासम् अनुभोक्तुं शक्नुमः इति मार्कण्डेयमहर्षिः धर्मराजम् उद्बोधितवान्।